श्रीमद् वाल्मीकि रामायणं किष्किंधा कांडं पंचचत्वारिंशः सर्गः। गृहीत सुग्रीव सुग्रीव निदेश विनतादयः कीशादिपाः सवीरवादं गर्जन्तः स्वस्वाहिनी मनुकं कर्षन्तः सुग्रीवोद्दिष्टां स्वस्वदिशं अभिप्रतरस्तिरे। सर्वांश्चाहूय सुग्रीवः प्लवगान् प्लवगर्षभः समस्तांश्चाब्रवीत् राजा रामकार्यार्थसिद्धये। एवमेतत् विचेतव्यं भवद्भिर्वानरोत्तमैः तदुग्रशासनं भर्तुर्विज्ञाय हरिपुङ्गवाः शलभाइव सङ्गच्छाद्य मेदिनीं सम्प्रतस्थिरे। रामः प्रस्रवने तस्मिन् नयवसत् सह लक्ष्मणः प्रतीक्षमानस्तं मासं सीतादिगमने कृतः। उत्तरां तु दिशं रम्यां गिरिराजसमावृताम् प्रतस्थे सहसा वीरो हरिशतबलिस्तदा। पूर्वां दिशं प्रतिययो विनतो हरियूतपः ताराङ्गदादिसहितः प्लवगः पवनात्मजः। अगस्त्याचरितामाशां दक्षिणां हरियूतपः पश्चिमां च दिशं घोरं सुषेणः प्लवगेश्वरः। प्रतस्थे हरिशार्दूलो दिशं वरुणपालितां ततः सर्वा दिशो राजा चोदयित्वा यथाततम्। कपिसेनापतिर्वीरो मुमोदसुखितसुखम् एवं संचोदिता सर्वे राज्ञा वानरयूतपाः। स्वां स्वां दिशमभिप्रेत्य त्वरिता सम्प्रतस्थिरे। आनयिष्यामहे सीतां हनिष्यामश्च रावणं नदन्तश्चोन्नदन्तश्च गर्जन्तश्च प्लवङ्गमाः। क्षेडन्तो धावमानश्च विनदन्तो महाबलाः। एवं संचोदिता सर्वे राज्ञा वानरयूतपाः। आनयिष्यामहे सीतां हनिष्यामश्च रावणम् अहमेको वदिष्यामि प्राप्तं रावणमाहवे। ततश्चोन्मत्य सहसा हरिष्ये जनकात्मजाम्। वेपमानां श्रमणाद्य भवद्भिस्थीयतामिति। एक एव हरिष्यामि पातालादपि जानकीं। विधमिष्याम्यहं वृक्षान् धारयिष्याम्यहं गिरीन्। धरणीं धारयिष्यामि क्षोभयिष्यामि सागरान्। अहं योजनसङ्ख्याया प्लवेयं नात्र संशयः। शतयोजनसङ्ख्याया शतं समाधिकं ह्यहं। भूतले सागरे वापि शैलेषु च वनेषु च पातालस्यापि वा मध्ये न ममाच्छिद्यते गतिः। इत्येकैकस्तदा तत्र वानरा बलदर्शिताः। ऊचुश्च वचनं तस्य हरिराजस्य सन्निधौ। इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे पञ्चचत्वारिंशः सर्गः।